हरि ओम। अथ श्रीमद्भागवते महापुराणे दशमस्कन्धे षष्ठोऽध्यायः। श्रीशुक उवाच। नन्दः पथिवचः शौरेर्न मृषेति विचिन्तयन् हरिं जगाम शरणम् उत्पातागमशङ्कितः। कंसेन प्रहिता घोरा पूतना बालघातिनी शिशुश्चचार निघ्नन्ति पुरग्राम व्रजादिषु। न यत्र श्रवणादीनि रक्षोघ्नानि स्वकर्मसु कुर्वन्ति सात्वतां भर्तुर्यातु धान्यश्च तत्र हि। साखेचर्ये कदोपत्य पूतनानन्दगोकुलं योषित्वा माययात्मानं प्राविशत् कामचारिणी। तां केशबन्धव्यतिशक्तमल्लिकां बृहन्नितम्बस्तनकृच्छ्रमध्यमाम् सुवाससं कम्पितकर्णभूषणात्विषोल्लसत्कुन्तलमण्डिताननाम् वल्गुस्मितापाङ्गविसर्गवीक्षितैर्मनोहरन्तीं वनितां व्रजौकसाम् असम्मतां भोजकरेण रूपिणीं गोप्य श्रियं द्रष्टुमिवागतां पतिम्। बालगृहस्तत्र विचिन्वति शिशून् यदृच्छयानन्दगृहे सदन्तकम्। बालं प्रतिच्छन्न निजोरुतेजसं ददर्श तल्पेऽग्निमिवाहितम्भसि। विबुध्यतां बालकमारिकाग्रहं चराचरात्मा स निमीलिते क्षणः। अनन्तमारोपयदङ्कमस्तकम् यथोरगं सुप्तमबुद्धिरज्जुधीः। तां तीक्ष्णचित्तामतिवामचेष्टितां वीक्ष्यान्तराकोशपरिच्छदासिवत्। वरस्त्रियं तत्प्रभया च दर्शिते निरीक्ष्यमाणे जननी यतिष्ठताम्। तस्मिन् स्तनं दुर्जरवीर्यमुल्बणं घोराङ्कमादाय शिशोर्ददावथ। गाढं कराभ्यां भगवान् प्रपीड्य तत् प्राणैः समं रोषसमन्वितो बिभत्। सा मुञ्च मुञ्चालमिति प्रभाषिणी निष्पीड्यमानाखिलजीवमर्मणि। विवृत्य नेत्रे चरणौ भुजौ मुहुः प्रस्विन्नगात्रा क्षिपतिरुरोदः। तस्यास्वनेनातिगम्भीररंवसा साद्रिर्महीद्यौश्च चचालसग्रहा। रसादिशश्च प्रतिनेदिरे जनाः पेतुक्षितौ वज्रनिपातशङ्कया। निशाचरित्थं व्यथितस्तनाव्यसुर्व्यादाय केशांश्चरणौ भुजावपि। प्रसार्य गोष्ठे निजरूपमास्थिता वज्राहतो वृत्र इवापतन् नृप। पतमानोऽपि तद्देह स्त्रीगव्युत्तरद्रुमान् चूर्णयामास राजेन्द्र महदासीत् तदुद्भतम्। ईशामात्रोग्रदंष्टास्यं गिरिकन्दरनासिकं गण्डशैलस्तनं रौद्रं प्रकीर्णारुणमूर्धजम्। अन्धकूपगभीराक्षं पुलिनारोहभीषणं बद्धसेतुभुजोर्वङ्घ्री शून्यतोयरदोदरं। सन्त्रस्तसुस्म तद्वीक्ष्य गोपा गोप्यः कलेवरं पूर्वं तु तन्निस्वनित
भिन्नरुत्कर्णमस्तकाः बालं च तस्या उरसि क्रीडन्तमकुतो भयम् गोप्यस्तूर्णं समभ्येत्य जगृहुर्जातसम्भ्रमाः यशोदा रोहिणीभ्यां ताः समं बालस्य सर्वतः रक्षां विदधिरे सम्यक् गोपुच्छभ्रमणादिभिः गोमूत्रेण स्नापयित्वा पुनर्गोरजसार्भकं रक्षां चक्रुश्च शकृता द्वादशाङ्गेषु नामभिः गोप्यः संस्पृष्टसलिला अङ्गेषु करयोः पृथक् न्यस्यात्मन्यथ बालस्य बीजन्यासमकुर्वत अव्यादजोङ्घ्रिमणिमांस्तव जान्वतोरु यज्ञोच्युतः कटितटं जठरं हयास्यः हृत्केशवस्त्वदुरैशैनस्तु कण्ठं विष्णुर्भुजं मुखमुरुक्रमैश्वरकम् चक्र्यग्रतः सह गदो हरिरस्तु पश्चात् त्वत्पार्श्वयोर्धनुरसि मधुवाजनश्च कोणेषु शङ्ख उरुगायौ पर्युपेन्द्रस्तार्क्ष्यक्षितौ हलधरः पुरुषः समन्तात् इन्द्रियाणि ऋषिकेशः प्राणान्नारायणोऽवतु श्वेतद्वीपपतिश्चित्तं मनो योगेश्वरोऽवतु कृष्णगर्भस्तु ते बुद्धिम् आत्मानं भगवान् परः क्रीडन्तं पातु गोविन्दः शयानं पातु माधवः व्रजन्तमव्याद्वैकुण्ठ आसीनं त्वां श्रियः पतिः भुञ्जानं यज्ञभुक् पातु सर्वग्रहभयङ्करः डाकिन्यो यातु धान्यश्च कुष्माण्डायैर्भकग्रहाः भूतप्रेतपिशाचाश्च यक्षरक्षो विनायकाः कोटरा रेवती ज्येष्ठा पूतना मातृकादयः उन्मादाये यपस्मारा देहप्राणेन्द्रियद्रुहः स्वप्नदृष्टा महोत्पाता वृद्धबालग्रहाश्चे सर्वे नश्यन्तु ते विष्णोर्नामग्रहणभीरवः। श्रीशुक उवाच इति प्रणयबद्धाभिर्गोपिभिः कृतरक्षणं पाययित्वा स्तनं माता स्यन्यवेशयदात्मजम् तावन्नन्दादयो गोपा मथुराया व्रजं गताः विलोक्य पूतना देहं बभूवोरतिविस्मिताः नूनं बतार्षि सञ्जातो योगेशो वासमाससः स एव दृष्टो ह्युत्पातो यदाह नकदुन्दुभिः कलेवरं परशुभेश्चित्वा तत्ते व्रजौकसः दूरे क्षिप्त्वा वयवशो न्यदहन् काष्ठधिष्ठितं दह्यमानस्य देहस्य धूम्रश्चा गुरुसौरभः उत्थितः कृष्णनिर्भुक्तः सपद्या हतपाप्मनः पूतना लोकबालग्नी राक्षसी रुधिराशना जिघांसयापि हरये स्तनं दत्वापसद्गतिं किं पुनः श्रद्धया भक्त्या कृष्णाय परमात्मने यच्छन् प्रियतमं किं नु रक्तास्तन्मातरो यथा पद्भ्यां भक्तहृदिस्थाभ्यां वन्द्याभ्यां लोकवन्दितैः अङ्गं यस्या समाक्रम्य भगवान् अपि पत्स्तनम् यातु धान्यपि सा स्वर्गमवाप जननी गतिं कृष्णभुक्तस्तनक्षीराः
किमु गावो मातरः पयांसि यासामपि पुत्रस्नेह स्नुतान्यलम् भगवान् देवकी पुत्रः कैवल्याद्याखिलप्रदः तासामविरतं कृष्णे कुर्वतीनां सुतेक्षणम् न पुनः कल्पते राजन् संसारो ज्ञानसम्भवः कटधूमस्य सौरभ्यमवघ्राय व्रजौकसा किमिदं कुते वेति वदन्तो व्रजमाययुः ते तत्र वर्णितं गोपैः पूतना गमनादिकम् श्रुत्वा तन्निधनं स्वस्ति शिशोश्चासन् सुविस्मिताः नन्दस्वपुत्रमादाय प्रीत्या गतमुदारधीः मूर्ध्युपाघ्राय परमां मुदं लेभे कुरुद्वः एतत्पूतना मोक्षं कृष्णस्यार्भकमद्भुतं शृणुयात् श्रद्धया मर्त्यो गोविन्दे लभते रतिम् हरिः ओं श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे षष्ठोऽध्यायः। श्रीकृष्णार्पणमस्तु।